श्रीगुरुभ्यो नमः। हरिः ॐ गणानां त्वा गणपतिं हवामहे कविं कवीनाम् उपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणस्पतः न शृण्वन्नोतिभिस्सेदसादनम् प्रणो देवी सरस्वती वाचेभिर्वाजिनीपति धीनामवित्रयवतो गणेशाय नमः सरस्वत्यै नमः श्रीगुरुभ्यो नमः हरिः ॐ हिरण्यवर्णां हरिणीं सुवर्णरजस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातभेदो महावः तां महावः जातभेदो लक्ष्मीमनपगामिनीं अस्यां हिरण्यं विन्देयं कामश्वं पुरुषाणहम् अश्वभूर्भां रथमध्यामस्तिनाथ प्रबोधिनीं ह्रियं देवी भवये श्रीर्महादेवी जुषतां तां सोऽस्मितां हिरण्यप्राकारां आर्द्रां ज्वलन्तीं तृप्तां दर्पयन्तीम् अग्ने स्थितां पद्मवर्णां दामिवो पद्मये श्रियं चन्द्रां प्रभासां यशदा ज्वलन्तीं श्रियं लोके देवजुष्टावतारा तां पद्मिनीं शरणमहं प्रपद्ये अलक्ष्मीर्मेनश्यतां त्वां वृणे आदित्यवर्णे तमसोऽजि जातो वनस्पतित्तव वृक्षोदबिल्वा तस्य फलानि तपसानुसन्तमायान्तराख्या भाख्या अलक्ष्मीः उपैतु मां देवसः कीर्तिश्च मणिना सह रासुर्भूतोऽस्मरास्येऽस्मिन् कीर्तिमिद्धिं ददातु मे उत्तिभासामलां ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वान्युन्नुतमे गृहात् गन्धद्वारां दुराधर्शानित्यपुष्टां करेशिणीः ईश्वरेऽहं सर्वभूतानां दामिवो पद्मये श्रियं मनसक्काममाकोः जम्भासत्सत्यमशीमयि सोनां रूपमन्नश्च महिष्ये शेदान्यता कर्धमेन प्रजा भूता महिदम्बवकर्धमा श्रियं भासय मे कुले मातरं बद्धमालिनीम् आपश्रुतन्तु सग्धानि चक्लुत्वसमे गृहे दशदेवीं मातरं श्रियं भासय मे कुले आर्द्रां पुष्करणीं पुष्टिं मङ्गलां बद्धमालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातभेदो आवह आर्द्रां यष्करणीं यष्टिं सुवर्णां हेममालिनीम् ऊर्जां हिरण्मयीं लक्ष्मीं जातभेदो आवह आं महावः जातभेदो लक्ष्मीं मनमगामिनीः यस्यां हिरण्यं विन्देयं कामश्वं पुरुषाणहम् यस्तु च प्रयतो भूत्वा जुहुयाधाज्यवन्महम् प्रियपञ्चदशर्थ श्रीकामाः सततं जपेत् पद्माने पद्महूरो पद्माक्षी पद्मदम्बवे ब्रह्मा भजस्तु पद्माक्षी येन सौख्यं लभाम्यहम् अश्वधाहि गौधाहि धनधाहि महाधने धनमे दुष्टदां हेपि सर्वकामाक्षदै मे पुत्रपौत्रं धनं धान्यं मस्तभ्यादिकमं व्रतं यानाहं भवसि माता आयुष्मन्तं करोतु मां धनमग्निर्धनं वायुः धनं सूर्यो धनं वसो धनमिन्द्रो बृहस्पतिर्वरुणं धनमश्वरे ऐरते सोमं तव सोमं तवतुरत्रः सोमं धनस्य सोमिनामहं ददातु सोमिनः अक्रोधो न समाद्धर्यं न लोभो नाशुभामतिः भवन्तकृतपुण्यानां भक्तानां श्रेयसो आक्तं जपेत्ततः हर्षन्तु ते विभावरीजिमो अभ्रस्य विदुतः रोहन्तु सर्वभेदान्यमरुं मदिमोजहि पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मदलाय दाक्षि विष्णुप्रिये विष्णुमनूनुकूले तत्पादपद्मामहि सन्निधस्व आसा पद्मासनस्था विपुलगणिते पद्मपत्राय दाक्षि गम्भीरावर्तनाभिस्तनभरणमिता शुभ्रवत्सोत्तरीय लक्ष्मीर्दव्ये गजेन्द्रियै मणिगणखचितैः स्नापिता हे मुगम्भै नित्यं सा पद्महस्ता मम वसुगृहे सर्वमाङ्गल्ययुक्ता लक्ष्मीर्तेन समुद्रराजनयां श्रीरङ्गदामेश्वरीं दासीभूतसमस्तदेवनितां लोकैकदीपां गुरां श्रीमन्मन्दकटाक्षलब्धविवर्मेन्द्रगङ्गाधरां तां त्रैलोक्यकुटुम्बिनीं सर्वविधां वन्दे मुकुन्दप्रियां सिद्धलक्ष्मीर्मोक्षलक्ष्मीर्जयलक्ष्मीर्सरस्वते श्रीलक्ष्मी परलक्ष्मीश्च प्रसन्ना मम सर्वदा वराङ्कुशोपाशमभीतमुद्रां करैः वहन्ते कमलासनश्च बालार्ककोटिप्रतिभां तनेध्रां वदेहमाध्यान्तकधीश्वरीं त्वां
सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तुते नारायणि नमोऽस्तुते नारायणि नमोऽस्तुते सरसिजनिलये सरोजगस्ते धवलकरासुगन्धमाहाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतकरे प्रसीदमह्यम् विष्णुभक्ते क्षमादेवी माधवी माधवप्रियम् विष्णोः प्रियसखिदेवी रामां यञ्चतवल्लभम् महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् श्रीवत्सस्य मायुश्च मारोग्यमावर्धातु भवमानमय्यत् अन्यं धनं वशुं भौपुत्रलाभं सततं संवत्सरं दीर्घमायुः ॐ जातवेदसे सुनभामसो मम राधीयतो निदहाधिवेद तरः परिषदसर्गानि विश्वानादेव सिन्धुन्दरिताध्यग्ने आमग्निवर्णां तपसा चलन्तीं वैरोचनीं कर्मफले चतुष्टाम् दुर्गां देवीं शरणमहं प्रपद्ये सुदरसरसे नमः अग्नेत्तं पारयानुभ्योऽस्मान् स्वस्तिभिर्दुर्गान् विश्वा ोश्च पृथिवी बहुलानुर्वी भवातो गायतनयाय हियोः विश्वाणि नो दुर्गः जातवेदश्चिन्तन्देवादरिदादिवर्षि अग्नेत्रिवन्मुसा गुणाणोऽस्माकं बोद्धविदादमूलः अदुरिदाक्षत्रे
सुखिनो भवन्तु समस्तलोका सुखिनो भवन्तु